श्रीगुरुभ्यो नमः। हरिः ओम्। उद्भवक्षोभणो देवः, उद्भवक्षोभणो देवः, श्रीगर्भः परमेश्वरः, श्रीगर्भः परमेश्वरः, करणं कारणं कर्ता, करणं कारणं कर्ता, विकर्ता गहनो गुहः, विकर्ता गहनो गुहः, व्यवसायो व्यवस्थानः, व्यवसायो व्यवस्थानः, संस्थानस्थानदो ध्रुवः, संस्थानस्थानदो ध्रुवः, परिर्धे परमस्पष्ट, परिर्धे परमस्पष्ट, तुष्टपुष्टसुभेक्षणः, तुष्टपुष्टसुभेक्षणः, रामो विरामो विरतो, रामो विरामो विरतो, मार्गो नेयो नयो नयः, मार्गो नेयो नयो नयः, वीरशक्तिमतां श्रेष्ठो, वीरशक्तिमतां श्रेष्ठो, धर्मो धर्मविदुत्तमः, धर्मो धर्मविदुत्तमः, वैकुण्ठपुरुषप्राणः, वैकुण्ठपुरुषप्राणः, प्राणदप्रणवपृतुः, प्राणदप्रणवपृतुः, हिरण्यगर्भशत्रुघ्नो, हिरण्यगर्भशत्रुघ्नो, व्याप्तो वायुरधोक्षजः, व्याप्तो वायुरधोक्षजः, ऋतुः सुदर्शनः कालः, ऋतुः सुदर्शनः कालः, परमेष्टि परिग्रहः, परमेष्टि परिग्रहः, उग्रः संवत्सरो दक्षो, उग्रः संवत्सरो दक्षो, विश्रामो विश्वदक्षिणः, विश्रामो विश्वदक्षिणः। हरिः ओम्।